इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः परमानन्द झा। प्रथमम् मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य पूर्वाह्ने 11 वादने भारतस्य इदं प्रथमं चालकरहितं दिल्ली मेट्रो रेलयानं दृश्यश्रव्य प्रणालिकया समुद्घाटयिष्यति। प्रधानमन्त्री अब्रवीत् यत् भारतम् आत्मनिर्भरताभियानद्वारा सम्प्रति नूतन क्षमतानां विकासं विधत्ते। विदेशमन्त्री एस् जयशंकरः गतदिवसे कतरदेशे उद्योगपतीन् अमिलत्। भारते निवेशस्य स्वर्णिमावसरम् अधिकृत्य च तान् प्रामुख्येण समाह्वयत्। अपि च क्रीडाजगति भारतेन मेलबर्न क्रिकेट निकष स्पर्धायाम् आतिथेयम् ऑस्ट्रेलिया दलं विरुध्य प्रथमपाल्यां 30 धावनाङ्कैः अग्रेसरत्वं लब्धम्। कोरोना महामारीं विरुध्य देशः ऐक्यभावेन युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य पूर्वाह्ने 11 वादने भारतस्य इदं प्रथमं चालकरहितं दिल्ली मेट्रो रेलयानं दृश्यश्रव्य प्रणालिकया समुद्घाटयिष्यति। सहैव सः विमानपत्तन द्रुतगामी पथे सर्वोपयोगि राष्ट्रिय यात्रापत्र सेवायाः अपि शुभारम्भं विधास्यति। एतत् सेवारम्भेण सम्प्रति देशस्य कुतश्चिदपि भूभागात् सम्प्राप्ताः यात्रिणः रूपे बैंक पत्रं प्रयुज्य मेट्रो रेल यात्रां विधातुमर्हिष्यन्ति। अपरतः प्रधानमन्त्रिणा अद्यापराह्ने 4:30 भूयोप्येकं 100तमं कृषाण रेलयानं दृश्यश्रव्य प्रणालिकया समुद्घाटयिष्यते। एतच्च भारवाही रेलयानं महाराष्ट्रस्य संगोलास्थलात् प्रस्थाय पश्चिम बंगालस्य शालिमार प्रान्तं यावत् प्रधाविष्यति। अनेन कृषाण रेलयानेन कृषकैः समुत्पादितानि विभिन्नानि फलशाकानि ससौविध्यं वक्ष्यन्ते। केन्द्र प्रशासनेन येषां कृषकोत्पादानां वहनाय अर्धांशमितम् अनुदानम् उपलम्भयिष्यते। प्रधानमन्त्री श्री नरेन्द्र मोदी अब्रवीत् यत् भारतम् आत्मनिर्भरताभियानद्वारा सम्प्रति नूतन क्षमतानां विकासं विधत्ते। ह्यः आकाशवाण्याः मन की बात इति कार्यक्रमे श्रीमोदिना दिल्ली वास्तव्यस्य अभिनव बैनर्जिनः अनुभवं प्राकाशयत् यत् उपभोक्तारः इदानीं स्वदेशोत्पादान् प्रामुख्येण अभिवाञ्छन्तो दरीदृश्यन्ते। प्रधानमन्त्रिणा प्रोक्तं यदेतत् क्रान्तिकारी मनोवृत्ति परिवर्तनं देशवासिषु वर्षाभ्यन्तरे समायातं दृश्यते। तेन देशस्य विभिन्न वस्तूत्पादकाः उद्योगपतयः समाहूताः यत्तैः उत्पाद्यमानानि वस्तूनि गुणवत्तायाः वैश्विकं मानदण्डं यथा प्रपूरयेयुः तथा ते विशिष्य प्रयतेरन्। विदेशमन्त्री एस् जयशंकरः गतदिवसे कतरदेशे उद्योगपतीन् अमिलत्। भारते निवेशस्य अवसरम् अधिकृत्य च तान् प्रामुख्येण समाहूतवान्। श्री जयशंकरः सम्प्रति एतस्य खातिदेशस्य 2 दिवसीयां यात्रामुद्दिश्य दोहा नगरीं सम्प्राप्तो विद्यते। देशे कोविड-19 महामारीतः स्वस्थीभूतानां जनानां प्रतिशतता सम्प्रति प्रवर्ध्य 95.2 परिमिता सञ्जाता सूच्यते। इतः क्रिकेट जगति भारतेन द्वितीयस्यां मेलबर्न क्रिकेट निकष स्पर्धायाम् आतिथेयम् ऑस्ट्रेलिया दलं विरुध्य प्रथमपाल्यां 30 धावनाङ्कैः अग्रेसरत्वं लब्धमस्ति इति वार्ताः।